ॐ श्री गुरुभ्यो नमः श्रीमद्भगवद्गीता पदुनाल्कवाध्यायं गुणत्रयविभागयोगम् आरभश्लोकम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नातिज्ञानसङ्गेन चानघ ఓ పాపరహితుడా రజస్తమ గుణములలో సత్వగుణము పవిత్రమైనది కావుటచే ఇది ప్రకాశమైనది మరియు చాలా క్షేమదాయకమైనది ఇది సుఖ సాంగత్యము వలన జ్ఞానాభిమానము వలన మనుజుని బంధించును తత్ర తత్ర సత్వం సత్వం నిర్మలత్వాత్మలత్వాత్ तत्र सत्वं निर्मलत्वात् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् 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 तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन सुखसङ्गेन बध्नाति बध्नाति सुखसङ्गेन बध्नाति सुखसङ्गेन बध्नाति ज्ञानसङ्गेन ज्ञानसङ्गेन चानघ चानघ ज्ञानसङ्गेन चनघ ज्ञानसङ्गेन चानघ सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चनघ सुखसङ्गेन बध्नातिज्ञानसङ्गेन च नघा तत्र तत्र सत्वं सत्वं निर्मलत्वात् निर्मलत्वात् तत्र सत्वं निर्मलत्वात् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् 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 तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन सुखसङ्गेन बध्नाति बध्नाति सुखसङ्गेन बध्नाति सुखसङ्गेन बध्नाति ज्ञानसङ्गेन ज्ञानसङ्गेन चानघ चानघ ज्ञानसङ्गेन चनघ ज्ञानसङ्गेन चानघ सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चनघ सुखसङ्गेन बध्नातिज्ञानसङ्गेन च नघ तत्र सत्वं निर्मलत्वात् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ ज्ञानसङ्गेन चानघ तत्र सत्वं निर्मलत्वात् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ ज्ञानसङ्गेन चानघ <ण्यानासंगेनाचानगा> <द्यानासंगेनाचानागा> तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् <Cada����Le> तत्र स त्वं निर्मलत्वात् प्रकाशकमनामयम् चानघ सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ सुखसङ्गेन बध्नाति

सुखसङ्गेन बध्नाति ज्ञान तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघा तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ चानघ तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च न तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ न तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नातिज्ञानसङ्गेन चानघ तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन चा। तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ चा। तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् प्रकाश्ना तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन चानघ तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नातिज्ञानसङ्गेन चानघ सर्वं श्रीकृष्णार्पणमस्तु